आरम्भं करोतु महोदय। वक्रतुण्ड महाकाय सर्वकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। नमस्ते। धन्यवादः महोदय। धन्यवाद। नमस्ते महोदय। राजश्री महोदय नमस्ते। अस्तु, गतकक्षायाः विषये वा गृहकार्यस्य विषये वा प्रश्नाः सन्देहाः सन्ति वा? महोदय अहं न कर्तुं I could not do it. गृहकार्यं वा? चिन्ता नास्ति, यथा समयं तदा करोतु। इदानीं बहुव्रीहिसमासः कथमस्ति? गतकक्षा किञ्चित् सुलभम् आसीत् तस्मात् पुरा कक्षाः कठिनम् एव। सर्वम् एकसमये एव एकं श्लोकं ददाति चेत् बहु कष्टं भवति। यथा मया उक्तं, बहुव्रीहिसमासः कठिनः एव। सर्वेषु समासेषु बहुव्रीहि कठिनः, परन्तु तस्य कृते समयम् आवश्यकमस्ति। अतः एव वयं तत्र आरम्भं कृतवन्तः। द्वन्द्व and द्विगु are easy. Out of the remaining, Bahuvrihi is a little tough. I agree. That's why we are spending so much time on it. In the next class, so in today's class, we'll do the last two remaining types of Bahuvrihi. That's for the syllabus. In the next class, we'll do a full abhyasa of all the Bahuvrihi. प्रश्नाः सन्ति चेत् तस्मिन् समये पृच्छन्तु। विष्णुसहस्रनामं स्वीकरोतु। तत्र बहुत्र बहुव्रीहिसमासः दृश्यते बहुप्रदेशे। So try to, because most of us know Vishnu Sahasranamam and know the meaning more or less, it's easier to correlate with what we are learning. So that's one suggestion I can give. No chet, there's lots of shlokas, Shiva and Vishnu and all those. There's a website called greenmessage.org. Anantaram preshayami link. Tatra bahavaha shlokaः सन्ति. अर्थानपि तत्र दीयन्ते आङ्ग्लभाषायां। तत् दृष्ट्वा अपि टाली कर्तुं शक्नुमः। कक्षायां किं पठामः, श्लोके किम् अस्ति इति। After Bahuvrihi, other samasas will become easy. I wanted to spend a lot of time on this. That's why we are doing it, and we are doing very, very slow. Mahodaya. No, actually, I think the fault is from my side. I'm not able to practice, so I think if we practice, I think it will be better. Definitely.
फाल्ट् इति नास्ति, मयापि किञ्चित् अवगमनार्थं किञ्चित् समयम् अभवत्. इट् टुक् मी अ वैल् टु अण्डर्स्टाण्ड् इट्. चिन्ता नास्ति, शनैः शनैः आगच्छति. इफ् यु रिमेम्बर् वी had the same struggles with vibhakti. We had the same struggle with Anvaya Rachana. I remember when we were doing Anvaya Rachana in the last Varga, Malati Varga, nobody would come forward to do it. Maybe Rita Mahodaya, maybe Harsha Mahodaya, and maybe one or two. Everybody else, no, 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 not me, not me, not me. But at the end, everybody said, I want to do it, I want to do it, I want to do it. Give me a chance. So, evameva. सुलभमेव बहुव्रीहि समासः, चिन्ता नास्ति. अस्तु, अद्य वयं अन्तिमप्रभेदद्वयं पश्यामः. उपमानपूर्वपदबहुव्रीहिः, नै बहुव्रीहिः इति. तस्मात् पूर्वं किञ्चित् पुनरवलोकनं कुर्मः. समानाधिकरणबहुव्रीहौ किं भवति? समानाधिकरणं भवति. कुत्र? पूर्वपदस्य उत्तरपदस्य समानाधिकरणं भवति. इत्युक्ते किं? समानविभक्तिः भवति. विग्रहवाक्ये पूर्व उत्तरपदयोः समानविभक्तिः भवति. अत्र पूर्वोत्तरपदयोः विशेषणभावः अस्ति. अतः एव पूर्वपदम् उत्तरपदं च एकमेव विषयं सूचयतः. यत्र विशेषभावः अस्ति तत्र पदद्वयम् एकमेव विषये एकस्य विषये एव सूचनं कुर्वन्ति. यद् शब्दस्य तु भिन्नविभक्त्यन्तं भवति. यथा नीलकण्ठः, नीलः कण्ठः यस्य सः, पीतं क्षीरं येन सह पीतक्षीरः, दत्तधनः दत्तं धनं यस्मै सः. प्रथमान्तं योजनेन समानाधिकरणं भवति. व्यधिकरणे तु भिन्नं भवति. पूर्वपदम् उत्तरपदं भिन्नं विषयं सूचयन्ति. यथा चक्रपाणिः, पूर्वपदं चक्रम् इति किमपि सूचयति, उत्तरपदं पाणिः किमपि अन्यं सूचयति. अत्र विशेषणभावः नास्ति. अनन्तरं पूर्वपदम् उत्तरपदं भिन्नविभक्त्यन्तं भवति. तदेव भिन्नः समानाधिकरणः व्यधिकरणबहुव्रीहौ मध्ये. साधारणतया व्यधिकरणसमासे पूर्वपदं प्रथमान्तं भवति, उत्तरपदं सप्तम्यन्तं भवति. यत् शब्दं तु साधारणतया षष्ठ्यन्तं भवति. कदापि पूर्वपदं सप्तम्यन्तं भवति, उत्तरपदं प्रथमान्तं भवति. भाले नेत्रं यस्य सः भालनेत्रम्. एतावत्पर्यन्तं प्रश्नाः सन्ति वा? अस्तु. गतसप्ताहे वयं सहपूर्वपदबहुव्रीहिविषये किञ्चित् दृष्टवन्तः. अत्र सः पदस्य प्रथमान्तसुबन्तस्य योजनं भवति. पूर्वपदं सः भवति, उत्तरपदं किमपि तृतीयान्तं नामपदं भवति विग्रहवाक्ये. यथा लक्ष्मणेन सह वर्तते इति स लक्ष्मणः, नो चेत् सः लक्ष्मणः. अत्र किञ्चित् भिन्नमस्ति विग्रहवाक्यम्. अत्र यत् शब्दं न दृश्यते. उत्तरपदं तृतीयान्तं भवति. वर्तते इति पदद्वयं समस्तपदे नास्ति, परन्तु विग्रहवाक्ये अस्ति. प्रथमा व्यधिकरणसमासे समानाधिकरणसमासे विग्रहवाक्ये तु यत् पदं समस्तपदे अस्ति तदेव दृश्यते, परन्तु अत्र
यत् पदं न दृश्यते किञ्चित् अन्यं पदं आगच्छति वर्तते इति आगच्छति यथा वयं दृष्टवन्तः बहुव्रीहिसमासस्य प्रभेदाः बहवः सामान्याधिकरणं कृतवन्तः व्यधिकरणं सह पूर्वपदं कृतवन्तः अद्य नै उपमान इत्यनयोः कुर्मः नै बहुव्रीहिः इति अस्ति का पठितुम् इच्छति हर्षा महोदय भवती कृपया पठतु आं महोदय नय बहुव्रीहिः नै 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 बहुव्रीहिः हा, अधनः जनः किमपि क्रेतुं न शक्नोति हा, अविद्यमानं धनं यस्य सः न विद्यते धनं यस्य सः हा। प्रथमं एतत् वाक्यं किं सूचयति अधनः जनः किमपि क्रेतुं न शक्नोति तस्य अर्थः कः Person who does not have wealth cannot be able to buy anything. आङ्ग्लभाषायाम् एवमेव अस्ति Yeah. सत्यं तस्य विग्रहवाक्यं वाक्यस्य रूपद्वयमस्ति अविद्यमानम् इत्युक्ते न द्रष्टुं शक्यते न दृश्यते विद्यमान एतत् कीदृशं पदमस्ति मान कुत्र आगच्छति साणच् षाणच् सत्यं अविद्यमानं धनं यस्य सः इत्युक्ते किं यस्य धनं न दृश्यते किमर्थं न दृश्यते तस्य समीपे धनं नास्ति तदेव द्वितीयविग्रहवाक्यम् अपि सूचयति न विद्यते विद्यते अस्ति भवति इत्यपि वक्तुं शक्नुमः न अस्ति धनं यस्य सः न भवति धनं यस्य सः एतदपि वक्तुं शक्नुमः अर्थं तु समानमेव अवगतं वा अवगतम् प्रश्नाः सन्ति वा अत्र न महोदय अस्तु अग्रे प्रशान्त महोदय भवान् पठतु आं महोदय अपुत्रः दशरथः पुत्रार्थं यागं करोति अर्थं किम् अस्ति अर्थः अत्र अत्र दशरथः पुत्र न विद्यते न अस्ति विद्यते आ, यतः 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 यागं करोति अतः यागं करोति उत्तमम् अतः यागं करोति अत्रापि विग्रहवाक्यं पठतु द्वयमपि पठतु अविद्यमानः पुत्रः यस्य सः अविद्यमानः नाट् प्रेजेंट इत्यर्थः यस्य पुत्रः अविद्यमानः whose son is not present because there is no son एवं द्वितीयं न विद्यते पुत्रः यस्य सः अवगतं वा न अस्ति महोदय न पुत्रः यस्य विद्यते अर्थं अस्ति भवति इत्यर्थः न अस्ति पुत्रः यस्य सः न अस्ति पुत्रः यस्य सः न भवति पुत्रः यस्य सः राजश्री महोदय तृतीयं पठतु अनपत्यः पुरुषः अनुदिनं दुःखम् अनुभवति अर्थः कः अनपत्यः अत्र विग्रहवाक्यं दृष्ट्वा प्रयत्नं करोतु न विद्यते अपत्यम् अपत्यम् इत्युक्ते किम् तस्य अपत्यं पुत्रः वा
पुत्रः वा पुत्री, चैल्ड्, सन्तानम् इति स्वीकरोतु। यस्य सन्तानं नास्ति सः असन्तानः, नो चेत् यस्य अपत्यं नास्ति सः अनपत्यः। पठतु विग्रहवाक्यं। न विद्यते अपत्यं यस्य सः। न अस्ति अपत्यं, न भवति अपत्यं यस्य सः। अत्र एकं विषयं पश्यन्तु। विग्रहवाक्यं विग्रहवाक्यस्य रूपद्वयमस्ति। प्रथमरूपे अविद्यमानं धनं यस्य सः, अविद्यमानः पुत्रः यस्य सः एवं भवति। द्वितीयरूपमस्ति न विद्यते धनं, न विद्यते पुत्रः, न विद्यते अपत्यम् एवम् अस्ति। कोविदपुस्तके द्वितीयं रूपम् अस्ति। न विद्यते पुत्रः यस्य सः, न विद्यते धनं यस्य सः, न विद्यते अपत्यं यस्य सः एवं रूपं कोविदः पुस्तके अस्ति। परीक्षायाम् एवमेव लिखन्तु। परन्तु अन्यत्र समासः इति एकं पुस्तकमस्ति, जानन्ति किल? तत्र अविद्यमानः पुत्रः यस्य सः, अविद्यमानं धनं यस्य सः एवम् अस्ति। Both are correct. In the Kovida book, the second form is given. That is why we will study it in the second form. But nothing wrong with doing it in the first form. This is how it is in the Samasaha book and in other places. Even the Sutra says the same thing. Avidyamanam iti padam subantena samasyate. So you join the avidyamanam padam with some subanta to get nai bahurihi. Atra avidyamanam subanta is dhanam yasya saha. So this is how it is in the sutra. But in the Kovida book, it is in the second form. So we will follow the second form in this class. Avagatam? Mahodaya. But I have a Avagatam. Rajeshri Mahodaya, pruchatu kim asti? Slide, can you show? तत्र पुत्रः अस्ति, किन्तु अपत्यं तत्र अपत्यः इति नास्ति वा? अपत्यम्, it is an apumsakalinga word, is it? Apatyam. परन्तु अत्र पश्यतु यस्य सः. So anapatya is the प्रातिपदिकं. यस्य सः अस्ति अतः अनपत्यः. स्त्री अस्ति चेत् अनपत्या, नपुंसकम् अस्ति चेत् अनपत्यम्. विग्रहवाक्यम् अपत्यः इति नास्ति वा? न एवं न, अपत्यमेव नपुंसकलिङ्गं पदमस्ति। यथा अत्रापि पश्यतु धनम् अस्ति, परन्तु समस्तपदे धनः अस्ति। अधनः पुरुषः, अधना महिला, अधनं मित्रम् एवम्। अवगतम्? अस्तु महोदय। एकमपि अन्यं विषयम् अस्ति, अन्तिमं पठतु कृपया राजश्री महोदय। समस्त अन्यपदयोः कीदृशसम्बन्धः? अत्र अधनः जनः, अपुत्रः दशरथः, अनपत्यः पुरुषः इत्यादि विशेषणभावः। साधारणतया यत्र बहुव्रीहिः अस्ति तत्र अन्यपदस्य समस्तपदस्य विशेषणभावः अस्ति। किमित्युक्ते समस्तपदम् अन्यपदं सूचयति। महोदय प्रश्नः। प्रायः किञ्चित् भिन्नः भवितुम् अर्हति एतत्, परन्तु अपत्यम् इति अस्ति किल, तद् पुनः एकवारं नै बहुव्रीहिः नास्ति किल, तद् केवलं स्टाण्ड् अलोन् शब्दः किल? स्टाण्ड् अलोन् शब्दमेव, सत्यम्। अस्तु।
न पति पत्यं विद्यते एवं नास्ति. दट्स् एक्चुअली अ गुड क्वेश्चन. अपत्यम् इत्युक्ते तस्य अर्थः कः? मयापि दृष्टं परन्तु हा. सम्यक् द्रष्टुं न शक्नोमि ततः एव न दीयते वा तत्र? न- हा, अपत्यं राजश्री महोदय नपुंसकलिङ्गं पदमस्ति. ओ हा. अस्तु प्रायः अस्ति हा. पत्यं फाल् अपत Oh, astu. The family being upheld by them. Ah. So the one who has a apatyam will not, that family will not fall. Astu. Evam. डबल नेगेटिव Double negative. Hmm. वंशोद्धारं न भवति किल एवमेव अपत्यं. न पतति वंशः यस्मात् अपत्यं. पुत्रः पुत्री वा भवति चेत् वंशस्य उद्धरणं भवति. उत्तमम्. एकम् अन्यं दर्शयितुम् इच्छामि. अत्र अधनः अपुत्रः परन्तु अत्र अनपत्यः अपत्या परन्तु अत्र नकारः अस्ति अत्र नकारः नास्ति अत्र नकारः नास्ति. किमर्थं? कोऽपि गेस् कर्तुं शक्नोति वा? उपसर्ग डिफरेंट. कुत्र उपसर्ग? अन and apatya. किमर्थम् अपत्यं नास्ति अत्र? पदान्ते अकारः अस्ति. पदान्ते स्वराक्षराणि तत्र व्यञ्जनाक्षराणि. अपत्यम् इति पदान्ते अकारः अस्ति चेत् perhaps न अपत्यं धनम्. अत्रापि मकारः अस्ति अत्रापि मकारः अस्ति. no akarah no in the beginning, not padante, but in the beginning of the word. First, I'm sorry. I'm sorry. सत्यं. रामनारायण महोदय भवान् किमपि? तदेव स्वराक्षराः तत्र स्वराक्षराणि परन्तु तत्र व्यञ्जनाक्षराणि. सत्यम्. अत्र उत्तरपदं पश्यन्तु. उत्तरपदस्य प्रथमाक्षरम् अत्र स्वरः अस्ति अत्र व्यञ्जनम् अस्ति ध प. यत्र व्यञ्जनमस्ति तत्र अ एव भवति. यत्र स्वरः अस्ति तत्र नकारः आगच्छति. So apatyam, it starts with a swara. Therefore, we'll have a nakara. Putra, it starts with a vyanjana. Dhana, it starts with a vyanjana. Therefore, there is no nakara. Please remember this rule. This will apply to other samasas also. यथा मया उक्तम् अविद्यमानम् इति पदं सुबन्तेन समस्यते इति सूत्रम् अस्ति. अविद्यमानं प्रथमान्तं सुबन्तं योजनेन नै बहुव्रीहिः भवति. कोविदपुस्तके तु न प्रथमान्तं सुबन्तं इत्यनेन योजनेन नै बहुव्रीहिः अस्ति. रामु महोदय भवान् पठतु कृपया. विग्रहवाक्ये पूर्वपदम् उपमानं भवति. क्षम्यतां, कापी पेस्ट एरर् अस्ति अत्र. ओके. पूर्वपदं न दिस् इस् फॉर द नेक्स्ट स्लाइड. पूर्वपदं किं भवति? अ वा अन् वा भवति किल? ओके. क्षम्यताम्.
अ वा अन् वा भवति। उत्तरपदम् उत्तरपदं किं भवति? किमपि सुबन्तं भवति। उपमेयं भवति। न न सुबन्तं भवति, मम दोषः तत्र। पूर्वपदम् अकारः वा अकारः भवति, उत्तरपदं सुबन्तं भवति। यत् शब्दं साधारणतया षष्ट्यन्तं भवति। यस्य सः यस्या सा एवं राइट। यस्य सः यस्य सः यस्य सः यस्याः सा एवं। एतदपि पठतु। समस्तपदे उत्तरपदस्य प्रथमवर्णः व्यञ्जनं भवति, आ इति दृश्यते। यत्र उत्तरपदस्य प्रथमवर्णः स्वरः भवति, अन् इति दृश्यते। Just like we said. दृश्यते ले दृश्यान टङ्कणदोषः अस्ति तत्र दृश्यते दृश्या भवति दृश्यान। Why दृश्य? दृश्य is seen, right? श्या दृश्यते न शा शकारः No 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 no. विष्णु शा एव। दृश्यते न दृश्यते। महोदय सम्यक् एव वदति किल महोदय। शारदा शा एव आगच्छति किल। शारदा शा वा? न षण्मुख शा। दर्शयति सम्यक् एव सम्यक् दृश्यते। एव। कर्मणि प्रयोग क्षम्यतां। कर्मणि। ओ धन्यवादः। मया सर्वदा विष्णुशा इति चिन्तितम्। ओ शारदा शा वा? दृश्यम् अस्तु अस्तु। चित्रमपि अस्ति दृश्यम्। धन्यवादः, मम दोषः क्षम्यताम्। दर्शनं। सत्यं सत्यं सत्यम्। अस्तु, सो फार् सो गुड्। प्रश्नाः सन्ति वा? अवगतं वा सर्वेभ्यः? अग्रे सरामः। रोहिणी महोदय, भवती पठतु कृपया। महोदय one doubt. द्रष्टुं विष्णुशा। विष्णुशा द्रष्टुं। सत्यं। रोहिणी। नै बहुव्रीहि समस्तपदं त्रिषु लिङ्गेषु त्रिषु वचनेषु च भवति। अन्यपदस्य लिङ्गं वचनं च आश्रित्य। अवगतं वा? अधना पठतु। अधनः पुरुषः, अधना महिला, अधनं मित्रम्। अवगतम्। अपुत्रः, अपुत्रा, अपुत्रम्। अनपत्यः, अनपत्या, अनपत्यम्। एवमेव रूपाणि सन्ति। अनन्तरं रुक्मिणी महोदय, भवती पठतु कृपया। नमस्कारः महोदय। नमस्ते। उत्तरपदम् आकारान्तं स्त्रीलिङ्गम्, उत्तरपदस्य ह्रस्वः। वयं दृष्टवन्तः किल, उत्तरपदं यदि आकारान्त स्त्रीलिङ्गं भवति चेत् उत्तरपदस्य समासे ह्रस्वः भवति। विद्या। सो ओके, अविद्यः। न विद्या। अविद्यः।
यस्य सः सो विद्या इति उत्तरपदमस्ति आकारान्तं स्त्रीलिङ्गपदमस्ति अतः अविद्यः इति भवति पुल्लिङ्गे अविद्यः स्त्रीलिङ्गे किं भवति अविद्या अविद्या नपुंसके अविद्यम् अविद्यम् उत्तमम् since it's so the विशेष्यस्य वचनं लिङ्गमाश्रित्य एव आमां सत्यम् अविद्यः छात्रः अविद्या छात्रा विद्यार्थी अविद्य अनन्तरम् एतदपि वयं दृष्टवन्तः ईकारान्तः ऊकारान्तः ऋकारान्तः स्त्रीलिङ्गं पदम् उत्तरपदमस्ति चेत् किं भवति उत्तरपदस्य का प्रत्ययः योजनीयः स्मरति वा स्मरति मम प्रश्नः ओके अनधिकः अनधिका अनधिकम् अनधिकः ग्रामः यस्य नदी नास्ति अनधिका नगरी अनधिकं किमपि गृहम् So it's only for Strilinga, Mahodaya, not for स्त्रीलिङ्गा यत्र उत्तरपदमस्ति okay. So for Napumsakalinga or Pullinga, if the Rukarantam asti chet, no or ऋकारान्तं भिन्नमस्ति यदि पुल्लिङ्गे अपि ऋकारान्तमस्ति चेत् क प्रत्ययः योजनीयः okay. पश्यामः अग्रे उदाहरणमस्ति Okay. उत्तमः प्रश्नः परन्तु साधारणतया आकारान्तः ईकारान्तः ऊकारान्तः इति पुल्लिङ्गे नपुंसकलिङ्गे न दृश्यते किल Yeah, Nadi, it's not नदी ईकारान्त स्त्रीलिङ्गम् Vadhu is Vadhu is a Ukaranta Strilinga eva. अवधूकः Vadhuka. Okay. That person who does not have a vadhu. इकारान्तः अस्ति चेत् कोऽपि स्मरति वा किं भवति इति मतिवत् भवति तादृशमेव तिष्ठति परिवर्तनं न भवति सत्यम् इकारान्तः उकारान्तः अस्ति चेत् परिवर्तनं न भवति अमतिः पुल्लिङ्गे अमतिः स्त्रीलिङ्गे नपुंसकलिङ्गे अमत्यम् सर्वेभ्यः अवगतं वा एतत् विषयम् अतः अवगतं महोदय अस्तु अभ्यासान् कुर्मः रामनारायण महोदय आरम्भं करोतु न विद्यते अङ्गं यस्य सः अनङ्गः अनङ्गः किमर्थं नकारः अस्ति तत्र किमर्थं चेत् उत्तरपदस्य प्रथमाक्षरं स्वराक्षरम् अस्ति अङ्गम् इति इत्यस्य प्रथमवर्णः स्वरः अस्ति अतः अन् इति दृश्यते अनङ्गः मन्मथः रतेः पतिः हर्ष महोदय न विद्यते निन्द्रा यस्य सः अनिन्द्रा निद्रा निद्रा ओके निद्रा न निद्रा निद्रा न विद्यते निद्रा यस्य सः अनिद्रा अत्र पश्यतु छात्रः पुल्लिङ्गरूपमस्ति अतः किं भवति समस्तपदम् अनिद्रः अनिद्रः न ह्रस्वम् अनिद्रः अनिद्रः उत्तमं प्रशान्त तु महोदय वदतु रुक्मिणी महोदय प्रशान्त महोदय न विद्यन्ते गृहाणि येषां ते
जनाः ग्रहाणि नद्यः अग्रहिणी अग्रहाणः गृहं गृहे गृहाणि प्रातिपदिकं किं गृह ग्रह हाँ, गृह हाँ, अग्रह अगृहः अग्रिहः अगृहः एकवचनम् अत्र येषाम् अस्ति सो बहुवचनं किम् अग्रहाः अगृहाः रामः रामौ रामाः अगृहः अगृहौ अगृहाः अगृहाः जनाः शीतकाले रात्रिसमये कम्पन्ते अवगतं वा आम् राजश्री महोदय क्षम्यतां महोदय वदतु महोदय अनिद्रः परन्तु दि एक्स्प्लेनेशन् इस् छात्रः कक्षायां निद्राति बट् इट्स् इस् अनिद्रः he didn't sleep. He didn't sleep at home, so he's sleeping in the class. एवम् Oh, अद्य भवतः राजश्री महोदय न विद्यतः विद्यते ईशः यस्य सः अनीशः विष्णुः उत्तमम् अनीशः विष्णुः अर्थः कः अनीशः विष्णुः न विद्यते ईशः अनीशः विष्णुः सर्वान् पालयति इत्यस्य अर्थः कः न विद्यते ईशः यस्मिन् ईशः ईश्वरः नास्ति वा यस्मिन् न यस्य so there is nobody above Vishnu he doesn't have a god इत्यर्थः किमपि शिवः विष्णुः whoever you want to say it applies so who is above everything there is nobody above him इत्यर्थः परब्रह्मः एवम् अनीशा दुर्गा इत्यपि वक्तुं शक्यते अनीशा माया रोहिणी महोदय न विद्यते लक्ष्मीः यस्य तत् अलक्ष्मी दीर्घम् अस्ति चेत् उत्तरपदं किं भवति समस्तपदे अलक्ष्मी ईकारान्त अलक्ष्मीका परन्तु अत्र नपुंसकलिङ्गम् अस्ति तत् यस्य तत् अस्ति so what will it be अलक्ष्मीकम् उत्तमम् अलक्ष्मीकं पुल्लिङ्गे किं भवति अलक्ष्मीः वै हि नो अलक्ष्मीकः अलक्ष्मीकः स्त्रीलिङ्गे अलक्ष्मीका अलक्ष्मीकम् उत्तमम् महोदय it is in ह्रस्वं नास्ति चेत् it is लक्ष्मीकम् अलक्ष्मीकम् or अलक्ष्मीकम् ईकारान्तम् अस्ति चेत् कप्रत्यये योजनीयं किल yeah but Lakshmi so that लक्ष्मी doesn't एव नदीकम् oh okay if you so remember अनदीकः निदीका भवती करोतु एतस्य न विद्यते नाथः यस्याः सा तस्याः अनाथाः अनाथाः तस्याः अनाथा नाम अनाथा बालिकायाः that is षष्ठी बहुवचनम् एकवचनं बालिकायाः oh yeah बालिकायाः okay yeah अनाथायाः
अनाथायाः उत्तमम् सीतावत् सीतायाः अनाथायाः सो अत्र षष्ट्यन्तम् अस्ति अतः एव जस्ट लाइक बिफोर तस्याः इति योजनीयम् रामनारायण महोदय न विद्यते भ्राता यस्याः सा अभ्रातृका अभ्रातृका उत्तमम् कोऽपि प्रश्नः पृष्टः किल पुल्लिङ्गम् अस्ति भ्रातृ ऋकारान्त पुल्लिङ्गं पदमस्ति तत्रापि कप्रत्ययस्य योजनं भवति so it's wherever there is a rukaranta pada it is not just for strilinga even for pullinga there is the ka pratyaya that will show up in the samasta padam please make a note अर्थं जानाति किल सीतायाः भ्राता नास्ति केवलं अनुजा अस्ति so one who does not have a brother इत्यर्थः रामु महोदय न विद्यते विद्या यस्याः सा विद्याया विद्याया there is only prathama vibhakti only okay so akaranta dirgha akarantam strilingam asti so what will happen ka is to be added the ka is to be added for ikaranta rukaranta for akaranta it will become hrasva vidya okay just like nidra becomes nidra so avidya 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 is the pratipadikam because yatsyaha sa is a strilinga avidya yeah अविद्यः पुल्लिङ्गम् अविद्या स्त्रीलिङ्गम् अविद्यं नपुंसकलिङ्गम् उत्तमम् पुनः हर्ष महोदय विग्रहवाक्यं वदतु अबलः राजा युद्धे पराजयं प्राप्नोति अबलः न बलः यस्य सः न विद्यते बलं यस्य सः न अस्ति बलं यस्य सः बलं नपुंसकलिङ्गं पदमस्ति प्रशान्त महोदय अशिष्यः गुरुः उपहासः पात्रं भवति अवगतं वा अर्थम् उपहासपात्रम् अशिष्यः गुरुः गुरु शिष्य न गुरोः शिष्यः नास्ति चेत् तथा उपहासपात्रं भवति उपहास हिंदी भाषायाम् अपि अस्ति किल उपहास हंसने का पात्र हाँ सत्यम उसका मजाक उड़ाया जाता है समथिंग लाइक दैट प्रयत्नं करोतु विग्रहवाक्यं किम् शिष्यः न विद्यते शिष्यः यस्य सः उत्तमं न विद्यते शिष्यः यस्य सः राजश्री महोदय मलयाळं मध्ये उपहासस्य अपहास्यं भवति संस्कृते अपि अस्ति द्वयोः अर्थः समानमेव महोदय एकः प्रश्नः पृच्छतु महोदय in the first type of vigraha vakyam the shanach prayogah asti but no shatru prati prayogah kutah shanach
न विद्यते जानामि। इति विद्यते इति आत्मनेपदी पदं किल? ओके सत्यम्, उत्तमम्। न शृणोति रामनारायण महोदय। पुनः वदतु महोदय। मया उक्तम्, अतः विद्यते इति पदम् आत्मनेपदी पदं किल, अतः तत्र शानच् एव भवेत्। धन्यवादः। So in vidyamanam, so there is no shatru rupam, right? Because this is a atmanepadi, vidyamana. so if you use like na asti dhanam what would that be if you use another word instead of vidyate, if you use, or can you use any other word? It has to be vidyate. As I said, in the Kovida Pustakam, it is given as na vidyate. So in the Pariksha, write it as na vidyate. Astu, Artham avagamanartham na bhavati na asti iti manasi upayogam kartum shaknumaha. manasi eva. I mean, there is convention. We have to follow the convention. If you write it your own way, others may not be able to follow you. That's general. Okay. Yeah. कस्य क्रमः अस्ति? मम क्रमः। करोतु महोदय। अविद्यः जीवने कष्टम् आप्नोति। अविद्यः न विद्यते विद्यः। न विद्यते यस्य सः। न विद्यते विद्या न विद्यते विद्या। नो विद्यः यस्य सः। No. It's the so उत्तरपदं किम्? विद्या। विद्या अस्ति चेत् किं भवति? स्त्रीलिङ्गम्, आकारान्तं स्त्रीलिङ्गं विद्या। Vidya. Then add a in front of that, or an, because this is a vyanjana, it's only a. Avidya is the pratipadikam. पुल्लिंगे अविद्यः, नपुंसकलिंगे अविद्यम, स्त्रीलिंगे अविद्या। अविद्या। इदानीं करोतु। अविद्यः न महोदय अत्र विशेष्यं नास्ति। न विशेष्यं न दीयते। अविद्यः पुरुषः। क्षम्यताम्। I definitely need a proofreader. परन्तु तदपि अविद्यः इति पुल्लिङ्गमेव, अतः न विद्यते विद्यः एव भवति न? No, there is no thing called vidyaha. It is vidya only, right? What is the linga of vidya? But you are saying purushaha. Purushaha is the because it comes from yasya sa. Qualifying, okay. यदि यस्याः सा अस्ति चेत् अविद्या इति भवति। अस्तु, पुनः एकवारं दर्शयामि। See, vidya iti, okay, let's make this na asti vidya yasya saha. So vidya uttarapadam asti, akaranta strilingam asti. Because of the strilinga rules that we studied in a previous class, it will become hrasva form, vidya. So for a pullinga, it will be vidya, strilinga vidya, napumsakalinga vidyam. And because na asti, we add the a in front to get avidyaha, avidya, avidyam. So
अविद्या इत्यस्य अविद्या महिला चिन्तयतु। विग्रहवाक्यं किं भवति राजश्री महोदय? अविद्या महिला न विद्यते विद्या यस्या सा। एवमेव। इदानीम् अवगतं वा? आम्। आम्। वाक्ये अपि अविद्यः जीवने कष्टम् अनुभवति इति तद् वरं साधु एव किल? साधु एव, इट्स् जस्ट फॉर एडिशनल क्लारिफिकेशन। राजश्री महोदय इदानीम् अवगतं वा? आं महोदय, धन्यवादः। रोहिणी महोदय। आप्नोति आप्नोति अर्थं किम्? प्राप्नोति, लभ्यते। आम् महोदय, धन्यवादः। रोहिणी महोदय। सूर्यस्य रतसा रतिः अरुणः अनूरुः। कोऽपि जानाति वा अरुणः क्या विशेषः अस्ति एकः? सूर्य भगवान् इत्यस्य रथसारथिः अस्ति, तस्य नाम अरुणः अस्ति किल? What is the विशेष? What is the specialty about him? गरुडस्य अग्रजः, अनन्तरं तस्य पादौ नास्ति स्तः। पादौ ऊरुः, is lame from the thigh and below. ऊरुः इत्युक्ते thigh. So he does not have thighs. कथा अस्ति, कदापि श्रावयामि। ऊरुः इत्युक्ते थै। न विद्यते ऊरुः यस्य सः। ऊरुः, he does not have two thighs. ऊरौ। ऊरुः उकारान्त, गुरुः। ऊरु। ऊरु. I also didn't write it like that. Uru. Uruhu api, it's okay, nothing wrong. Technically correct form is uru. He does not have two thighs. महोदय प्रश्नः, न विद्येते ऊरु यस्य सः नास्ति वा? सत्यं, विद्यते विद्येते, ऊरु अस्ति चेत् विद्येते। उत्तमम्, धन्यवादः। अग्रे कस्य क्रमः? मधुमती महोदय, I didn't call you so far, क्षम्यताम्। नमस्ते महोदय। अनश्वाः योधाः रणे हन्यन्ते। न विद्यते अश्वाः अश्वाः, तत्र योधाः is plural again. बहुवचनम् अस्ति। instead of यस्यः, यस्य सः, यस्य, ययोः, येषां येषां, येषां ते। ते। पुनः वदतु सम्पूर्णं। न विद्यते अश्वाः येषां ते। तत्र अश्वाः सो विद्यते वा, तस्य अपि बहुवचनं वा? न अस्ति अश्वः, विद्यन्ते। विद्यन्ते। उत्तमं, न विद्यन्ते अश्वाः येषां ते। उत्तमम्। अतः न विद्यते अश्वः
येषां ते अपि न वक्तुं शक्यते वा? न विद्यन्ते पुनः न पुच्छ विद्यते हा, विद्यते अश्वः येषां ते तादृशं न तदपि तादृशमपि सत्यं शक्यते। सत्यं technically it may not be true because many people don't ride the same horse परंतु व्याकरणरीत्या No, सम्यक् it can mean many people who did not have their respective horses. Yodaha. So there are many who did not have horses. So something like you not are like saying have, you are saying have, therefore vidyante only, right? Ashwaha, horses, you are saying. Ashwaha. Hmm. Yodaha. व्याकरणरीत्या it's okay, you can say it, but युद्ध समये everybody will have his own horse. तत् चिन्तयतु. No, those who did not have a single horse. अस्तु, एवमपि वक्तुं शक्नुमः. Yeah, that's what I was about to say. न विद्यन्ते अश्वः येषां ते. Nothing wrong with that. It's a even in English it's a gray area. You can say it both ways. रुक्मिणी महोदय. अर्थं किं महोदय कि अनश्वः योद्धाः रणे हन्यन्ते। प्रयत्नं करोतु, भवान् वदतु. योद्धाः अश्वाः न सन्ति न रणे हन्यन्ते। रण में kill or get killed? Get killed. कर्मणि प्रयोगः. हन्यते, हन्येते, हन्यन्ते. धन्यवाद. अपत्नीकः पुरुषः पत्न्यर्थं शोधनं करोति. पत्नी न विद्यते पत्नी यस्य सः अपत्नीकः. ईकारान्त स्त्रीलिङ्गं पदं पत्नी अस्ति. पत्नीकः. रामनारायण महोदय. अबुद्धिः छात्रा परीक्षां विफलं प्राप्तवती। न बुद्धि यस्याः सा. सत्यं, न विद्यते बुद्धिः यस्याः सा. अत्र ह्रस्व इकारान्त स्त्रीलिङ्गपदमस्ति, अतः परिवर्तनं न भवति समस्तपदे. हर्ष महोदय. अमातृका बालिका पितुः नयनदीपम् अस्ति. अत्र मातृ इस् अ ऋकारान्त शब्द. सो न विद्यते मातृ. अत्र पश्यतु, पत्नी, अश्वाः, विद्या, माता. माता. न विद्यते माता यस्याः सा. उत्तमं. न विद्यते माता यस्याः सा. अर्थम् अवगतं वा? न महोदय. प्रयत्नं करोतु. डोंट से न, प्रयत्नं करोतु. ईजी वाक्य ओनली. So what is अमातृका? मधुमती महोदय. Child without the mom. पितुः. Balika pituhu. Nayana deepam. That's what I didn't understand. It's not difficult. Nayana. What is Nayana? Nayana is I. Deepam. What is Deepam? Looks light. So
So she is the thing that brings light to his life. Evam chintayatu. Light of his Angla bhashayam prayah nasti. Apple of his eye kimapi asti. Light of his something like that. The light of his life. Light of his life. Satyam. अस्तु प्रश्नाः सन्देहाः सन्ति वा अग्रे सरामः अन्तिमः प्रभेदः उपमानपूर्वपद बहुव्रीहिः अत्र there are two types of upamana purvapada. Let's study both. Aham darshayami kim bhedah kim asti iti. Who did the last one? I forgot. Harsha Mahadeva. Anantaram Prashant Mahadeva. उपमान पूर्व पद बहुव्रीहि राजीव नेत्रः रामः अयोध्यां पालितवान् अवगतं वा आङ्ग्लभाषा राजीव नेत्रः राजीवम् इत्युक्ते किम् न जानामि कोऽपि जानाति वा न राजीवं कमलं कमलं तस्मात् पूर्वम् उपमानम् इत्युक्ते किम् विशेषणं विशेषणम् अनन्तरम् उपमा दीयते उपमा गाढिता सत्यम् आङ्ग्लभाषायां किम् अस्ति Simile. something that is similar to something else. So Rajiva Netraha Ramaha Ayodhyam Palitavan. So now tell me, Prashant Mahodaya, Angla Bhashayam api bhavati. Like eyes like lotus. Rama, whose Lotus eyes eyes. are like lotuses, he ruled over Ayodhya. Ayodhya. Uttamam. So Vigraha Vakyam Pathatu. राजीवे इव नेत्रे यस्य सः नेत्रे नेत्रद्वयम् अस्ति नेत्रं नेत्रे नेत्राणि so नेत्रे राजीवे so the two eyes are like two lotuses so राजीवे इव नेत्रे यस्य सः राजश्री महोदय वज्रहृदयः वैद्यः वित्तं विना वैद्यं न करोति अवगतं वा विग्रहवाक्यमपि पठतु वज्रम् इव हृदयं यस्य सः very hard-hearted person इत्यर्थः so अत्र उपमानम् अस्ति वज्रहृदयः so whose heart is like a vajra whose eyes are like rajiva like lotuses so these are all similes like they are being compared so atra hrudayam is being compared with vajram netram is being compared with rajivam so yatra comparison upamanam similarity iti asti tat upamana purvapade upamanam asti purvapadam upamanam asti rajiva is the upamanam for netra vajra is the upamanam for hrudaya evam रोहिणी महोदय संदर्भे एक हास्य सुभाषितम् अस्ति वदामि वैद्यराज नमस्तुभ्यं यमराज सहोदरा यमस्तु भवति प्राणान् वैद्यान् धनानि च सत्यं
रोहिणी महोदय। कुसुमचेताः कुसुमचेताः धनिकः भिक्षुकं धनं ददाति। चेताः चेताः इत्युक्ते चेतः Thoughts, brain, thoughts. यस्य मनः कुसुम कुसुम इत्युक्ते फ्लवर पुष्पं। सो कुसुमचेताः इत्युक्ते टेंडर हार्टेड कैंड हार्टेड टेंडर हार्टेड उत्तमं। सो अत्र चेताः अस्ति, प्रायः तस्य प्रातिपदिकं किं भवेत्? गतवासरे अपि दृष्टवन्तः वयं। चेतस् कुसुमचेतस् सकारान्तं उत्तमं। कुसुमचेतस् इति प्रातिपदिकम्। अर्थम् अवगतं वा महोदय? अत्रापि कुसुम इति उपमानं। सो द हार्ट is being compared to a flower. वज्रहृदयः कुसुमचेतः विलोमपदानि। सत्यं सत्यं। रोहिणी महोदय विग्रहवाक्यं। कुसुमम् इव चेतः यस्य सः। सो अत्र पैटर्न किम् अस्ति? पूर्वपदं पूर्वपदम् उपमानम् अस्ति। उत्तरपदं सुबन्तम् अस्ति। किमपि सुबन्तम्। इव इति अङ्गम् इव इत्युक्ते किम्? उपमावाचकम् as or As. like उपमावाचकम् satyam. So yasya saha, just like other bahuvrihi. So this is the pattern for writing the upamana purvapada bahuvrihi of the first type. There is one more type, we'll see in a second. महोदय प्रश्नः कुसुमचेता इति पदमस्ति किल चेताः इति चेतः इति नपुंसकलिङ्गपदं वा अतः एव कुसुमम् इति वा? प्रथमम् उत्तरपदस्य एव तत्र किं प्रथमं तत् लिखामः किल तद् अनुसृत्य एव पूर्वपदं भवति किल अतः तद् उपमानम्। आम् एकक्षणं तिष्ठतु। चेतस् इति सत्यं नपुंसकलिङ्गं पदमस्ति। चेतः चेतसि चेतांसि। सो अग्रे दर्शयामि, तद्दृष्ट्वा पैटर्न वदतु। एकक्षणं तिष्ठतु कृपया। अग्रे पठतु रोहिणी महोदय। समस्त अन्यपदयोः कीदृशः सम्बन्धः? विशेषण same thing. Vishesha. Whenever we say bahuvrihi, it has to be vishesha visheshana. विग्रहवाक्ये पूर्वोत्तरपदयोः विशेष विशेषणभावः अस्ति वा? Vajram Hrudayam. It goes to Ramnarayan's Prashna. Ramnarayan Mahoday's Prashna. Kusumam Chetaha. विशेषणमेव। विशेषण विशेष भावः प्रायः उपमान उपमेय भावः। So upamanam, this is upamanam, the whatever is the comparison. Upameyaha ityukte, that which is being compared to with compared, that object which is being compared. Atra Hrudayam is being compared to Vajram. So Hrudayam is called Upameyaha. That which it is being compared to is Upamanam.
न उपमान उपमेय भावः अस्ति। रुक्मिणी महोदय। उपमानवाक्यं वाचकम् अन्येन सुबन्तेन समस्यते। प्रथमं पदं पुनः पठतु। उपमानवाचकं सारी उपमानवाचकम् अन्येन सुबन्तेन समस्यते. So that is the technical definition according to the sutra. अन्येन उपमानम् अधिकं प्रथमान्तं। विग्रहवाक्ये किं भवति? विग्रहवाक्ये पूर्वपदम् उपमानं भवति, उत्तरपदम् उपमेयं भवति, यद् शब्दं साधारणतया षष्ट्यन्तां भवति। We have seen that. समस्तपदं त्रिषु लिङ्गेषु त्रिषु वचनेषु च भवति। अन्यपदस्य लिङ्गं वचनं च आश्रित्य। Just like before. So that was the first type. There is one more type of Upamana Purvapada. Ramnarayan Mahodaya, Bhavan Patatu Etat. Mahodaya, can I ask you a question? Pruchhat Mahodaya. So, Upamana Upameyam is not equal to Visheshana Visheshana. Because Shantakaram, Bhujagasayanam, they are not Upamana Upameyam. It is Visheshana. It is not like. Satyam. Shanta Akara is not like Shanta. Or Shanta is not like Akara. So here Upamana Upameyam is not Visheshana Visheshyam. So Prayah Udaharanani Pashyamaha, whether they are always Upamana Kshametam Visheshana Visheshava, or is it just talking about comparison? We'll see. Because here there are two things. Upamana Upameyam, two different things. There it is the Shantakaram is one thing. You are only defining that one thing. Satyam. So, one is very crudely, one is an adjective of the other. Adjective. Adjective is a very crude term because Visheshanam is a lot more than adjective. Pashyamaha udaharanani društva ante punaha visheshana vishesha bhavah asti va na va vadama. द्वितीयः प्रभेदः अस्ति उपमानपूर्वपदस्य रामनारायण महोदय भवान् पठतु कृपया। गजाननः गणेशः पार्वत्याः पुत्रः। अत्र गजाननः इत्युक्ते किम्? गजस्य आननम् इव गजस्य आननं यस्य अस्ति। गजस्य आननम् इव आननं यस्य अस्ति। गजस्य आननम् इव यस्य आननम् अस्ति। सो तत्र अर्थः कः? गजस्य आननम् इव आननम् अस्ति इत्युक्ते किम्? तस्य एकस्य आननं गजस्य आननात् सदृशम् अस्ति। सो तस्य गणेशस्य आननं गजमिव अस्ति वा गजस्य आननमिव अस्ति वा? गजस्य आननमिव अस्ति। साक्षात् गजसदृशं नास्ति, गजस्य आननात् सदृशम् अस्ति। No, again there is a difference. It is gajasya ananam eva. Gajasya ananam iva nasti. It is gajasya ananam eva. It is the head of Ganesha has got the head of an elephant. It is not like an elephant head. But it becomes okay technically if you follow the story. Satyam, an elephant's head was grafted onto his body. Satyam,
but after that it becomes his own head, right? So if you look at it that way, is his head like an elephant or is it like an elephant's head? Follow the difference there. So is Ganesha's head like an elephant or like an elephant's head? Astu Harsha Mahoday. It's like an elephant's head. So that is the bhinnatvam between the two types of upamana purvapada bahuvrihi. Atra gajam iva ananam yasya saha nasti, gajananam iva ananam yasya saha. So elephant's head is his Ganesha's head is similar to elephant's head. द्वितीयमपि पठतु महोदय. रामनारायण महोदय. हंसगमना नर्तकी सम्यक् नृत्यति. हंसगमना तत्र हंसगमना इव गमना यस्याः सा. गमनम् एव गमनं गमनं हंसगमनम् इव गमनं यस्याः सा. हंसगमनम् इव गमनं यस्याः सा. मधुमती महोदय, अर्थः कः? हंसगमनम् इत्युक्ते walking like a hamsa. So this gait iti walking एव न movement iti चिन्तयतु. So the Nartaki is dancing so well. So why is it compared to a Hamsa? Why is the Gamana compared to a Hamsa? Hamsa Gamana? यदि हंसः तरति तदा किं दृश्यते? तस्य पादौ दृश्यते वा? पादौ न दृश्यते किल? So it looks like it's floating on the water, very graceful, very smooth. You won't see the paddling under the water. So that is why it's called Hamsa Gamanam. So there is this Nartaki whose movements are so smooth, like the movements of a Hamsa, not like a Hamsa, but like the movements of the Hamsa. So that is the difference. In the previous type, the eyes are like lotuses directly, or the Hrudayam is like a Vajram. Parantu atra Ananam is like Gajananam. Gamanam is like Hamsa Gamanam. So the comparison is being made not to the Hamsa or to the Gaja, but to Gajasya Ananam, Hamsasya Gamanam. Tat Bhinnam Asti. Avagatam va? Could you repeat again, Mahoday? Atra pashyatu. What is Ganesha being compared to? To the elephant. Elephant. Ananaha is head. Or Elephant's head. It's not being compared to an elephant. Elephant's head. So Ganesha, whose head is like the head of an elephant. We are not saying whose head is like an elephant. We are saying whose head is like the head of an elephant. Same way, the dancer whose movements are like the movements of the Hamsa. We are not saying the dancer's movements are like the Hamsa. We are saying the movements are being compared to the movements of the Hamsa. That is the difference. Avagatam? Madhumati Mahoday. सदृश्यपदमपि अस्ति. किमस्ति राम महोदय? सदृश्यपदमपि अस्ति. गजगमनी. Madhumati. Mahodaya, so Samanadhikarana Bahudrihi Gajananaha, you would have said Gajananaha, Yasya
Gajasya Ananam Yasya Saha. I said that. Where do you remember in which class we said that? I'm Prichami. No. If I said that, then that is definitely a mistake. But I don't No, think. I'm asking how is it? It's very similar to that. In a way. Samanadhikarana Bahuvrihi. It's very. I'm confused between this and that. न तत्र विभक्तिः भिन्नः अस्ति किल गजस्य आननम् इत्युक्ते तत्र षष्टिः एकस्य प्रथमा आगच्छति किल समानाधिकरणे केवलं पूर्व उत्तरपदयोः विभक्त्यन्तं भवितव्यं किल So if Gajananaha Ganeshaha is given, you can still write it that way, right? Like what? Write it like what, Mahoday? In Samanadhikarana? No, it is not Samadhan Adhikarana because there is a comparison being made here. Samanadhikarane Neelaha Kantaha Yasya Saha. So whose Kantha is in blue color. Gajaha Ananaha Yasya Saha. No. Gajaha Anana, it means the elephant is the head. Iti arthaha agacchati. But elephant is not the head. Elephant. अन्ये प्रश्नाः सन्ति वा? अत्र विग्रहवाक्ये समस्तपदे किमपि पैटर्न दृश्यते वा? Mहोदय, like as you said, Gajananah Yasya Saha, but there also like if you जिसके पास हाथी का सिर है, like जिसके पास, like how will you differentiate it? Yes. वाक्यं वदतु. No, the same which she said. Gajananah Yasya Saha. Or if जिसके पास हाथी का सिर है, जिसके पास जिसका सिर हाथी का सिर है, हाथी के सिर के जैसा है, जैसे you can say it. So हाथी के सिर के जैसा है, हाथी के जैसा नहीं है. अगर like even if we say हाथी के जैसा है, that won't be also like one and the same thing. Like it, so उनका सिर हाथी के जैसा नहीं है, उनका सिर हाथी के सिर के जैसा है. यहाँ पर हाथी नहीं है, केवल हाथी का सिर है. सिर है. एवं अवगतम्? किंचित कन्फ्यूजन अस्ति, अहं जानामि. अभ्यासं कुर्मः. अत्र पश्यतु, समस्तपदे अत्र how many ananas are here in the Vigraha Vakya and how many gamanas are here in the Vigraha Vakya? Two. परंतु समस्तपदे एकमेव आननमस्ति, एकमेव गमनमस्ति. सो समस्तपदे उत्तरपदं न दृश्यते, उत्तरपदस्य लोपः भवति. So we don't say gajanana, we don't say hamsa gamana gamana. So we eliminate this, we exclude this in the samastapada. We should have said gajanana anana, but we only say gajanana. We should have said hamsa gamana gamana, but we exclude this or we omit this, so it is only hamsa gamana. अत्रापि विशेष विशेषणभावः एव. अग्रे who read the last part? क्षम्यताम्. रोहिणी महोदय, भवती पठतु.
उपमानपूर्वपद बहुव्रीहि उपमानवाचकम् अन्येन सुबन्तेन समस्यते अत्रापि उपमानवाचकं सुबन्तं योजनं भवति उपमानम् अधिकं प्रथमान्तं यथा पूर्वं परन्तु विग्रहवाक्ये किं भवति विग्रहवाक्ये पूर्वपदं समस्तं भवति पूर्वपदं समस्तं भवति so gajanana is the samastapada that is seen in the vigraha vakya also as it is hamsagamana is in the samastapada it is also seen in the vigraha vakya anantaram uttarapadasya लोपः भवति as I said uttarapadam samastapade na drishyate यत् शब्दं साधारणतया षष्ट्यन्तं भवति क्षम्यतां विग्रहवाक्येन समस्तपदे समस्तपदे त्रिषु लिङ्गेषु त्रिषु वचनेषु as before Mahodaya. So actually there are like two samasas, samastapadas are being created. Satyam, satyam. Satyam. Uttamam. Very good observation. So, atra gajananam, gajasya ananam, tatpurusha, hamsasya gamanam, hamsagamanam, satyam. So, embedded in this is one more samasa. We haven't studied it. So, we are taking it as it is for now. Parantu gajasya ananam iva ananam yasya saha. Satyam. Any other observations, questions, doubts? In the next slide, you said Purvapadam Samastam. What was that? Purvapadam Samastam means what? Vigrahavakye. In the Vigrahavakye, Purvapadam, it's taken entirely. Samastam. So Gajanana. So we are not taking only Gaja or we are not taking Anana. We are taking the whole thing in the Vigrahavakyam. Okay. Hamsagamana, we are taking the whole thing. Astu, astu. महोदय पृच्छतु महोदय भवता उक्तम् अधुना हंसगमनम् इति हंसस्य गमनम् इति साधारणतया तत्पुरुषे आगच्छति वा कर्मधारे प्रायः अन्यस्मिन् सन्दर्भे वयं पठामः किल एतत् सर्वं न श्रूयते महोदय रामनारायणस्य विवरणं न श्रूयते न सः प्रश्नः पृच्छतु वदतु रामनारायण केवलं तद् साधारणतया तद् तत्पुरुषे तिष्ठति वा कर्मधारये तिष्ठति वा इति मम प्रश्नः परन्तु प्रायः अन्यस्मिन् सन्दर्भे वयं पठिष्यामः अतः मया एव त्यक्तम् So hamsasya gamanam is that always in tatpurusha? Can it be? That's okay. We'll when we study those, we'll talk about those. अनन्तरं भवता दत्तं गृहकार्यमस्ति किल तत्रापि चामरकर्णः इति अस्ति तदपि चामरौ इव कर्णौ यस्य सः किल अथवा चामरौ इव कर्णौ यस्य सः Satyam, satyam. So I was hoping to finish Upamana Purvapada and anticipating that I included that in the Gruha Karyam. Can we do it? Can we go for 5 or 10 more minutes? I want to do some abhyasas before people forget. 10 minutes, is that okay?
Yes, Mahodaya, Mahodaya. I have to leave. I have a commitment. चिंता नास्ति. If you have to go, please. Okay. धन्यवादः. I will leave, but I will watch the video. अस्तु. राजश्री महोदय. खरमुखम् इव मुखं यस्य सः. खरमुखम्. खरम् इत्युक्ते खरः. खरः. What is a खरा? न जानामि. कोऽपि जानाति वा? खरा. दर्शयामि. Ass, donkey. स्क्रीन् महोदय, स्क्रीन् दर्शय. क्षम्यताम्. दृश्यते वा? आं महोदय. खरमुखम् इव मुखं यस्य सः. खरमुखः एव. First type or second type? Second. So it's not Kharamukha Mukha. So this is a clue. So the Uttara Padam in this is also repeated again. If it is, then it is the second type. Rohini Mahoday. Oh, we did this in the Udhyasa. Kusumam iva chetah yasya saha kusuma chetah Chetah. Kusuma chetah. Satyam. Kusuma Chetah. Madhumati Mahoday. Shurpaha iva nakhaha yasyaha sa. Shurpanakhaha. Ravana's sister, what is? Yeah, Shurpanakha. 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 What is Shurpa? Shurpa. Purvasmin kale gruhe kurvanti kila. They take the rice that they buy from the store and they do it like this. So the rice falls down and the other things stays. Something like a sieve? Not a sieve, but Winnowing. Winnowing. Correct. Mora. Satya. So why is that comparison being made? Her ears are so big, they look like Shurpaha. Kshamyatam, not eyes, her Nakhaha. fingernails. Fingernails, nakha. Prashant Mahodaya. Pundarike. Sorry, Mahodaya. Nakhaha, Shurpaha, even nakhaha yasyaha sa. Why has that nakha become nakaraha there? Natvam kimartham agachyati. This is a special Shurpa. It's not nakara, natvam, because there is a special sutra for a special case. Is it because of that repa there? No, I'm telling you, if you do the natvam rule, it should be shurpa nakha only, but this is a special case. So that rule won't apply here. It's a special case. Okay, thank you. So is this a first type?
उत्तमम् एतदपि वदतु फर्स्ट टाइप वा सेकंड टाइप वा इत्यपि वदतु फर्स्ट टाइप सत्यम् if it was the second type you would have said shurpanakhaha iva nakhaha yasyaha sa something like that so her fingernails look like shurpanakha that woman shurpanakha राम नारायण महोदय आगच्छति अस्तु प्रशांत महोदय पुंडरीके इव अक्षिणी यस्य सः पुंडरी पुंडरी पुंडराक्षिणी यस्य सः पुल्लिंग पुंडरी पुंडरी पुंडर what is pundarikam no न जानामि कोऽपि जानाति वा Lotus. कमलं कमलं श्वेतकमलं अक्षिणी इत्युक्ते किं प्रशांत महोदय eyes is it टू eyes अक्षि अक्षिणी अक्षीणि टू eyes so पुंडरीकं पुंडरीके द्विवचन so somebody whose eyes are like the lotuses अक्षिणे अक्षिणे पुंडराक्षिणी it will still remain pundari only पुंडरीका इति प्रातिपदिकं पुंडरीकाक्षिणी पुंडरीकाक्षः पुंडरीक अक्षः पुंडरीक अक्ष पुंडरीकाक्षः कः अस्ति पुंडरीकाक्षः विष्णु नारायण नारायण सत्यं राम नारायण अम्बुजे इव लोचने यस्य सः अम्बुजलोचनः अम्बुजलोचनः अत्र अम्बुज इत्युक्ते किम् कमलं किमर्थं कमलं what does the word ambuja itself mean water born out of water Ambujat ambuni janyate किं राजश्री महोदय born of water न संस्कृते भवती उक्तवती किम् अस्ति ambuni न from ambasi पंचमी विभक्ति ambas शब्दः अम्बु शब्दः so this is your unconsciously thinking of a different type of asa, which is good one ambu ambuni ambuni that is the prathama vibhakti we need panchami ambunah अम्बोहो वा ambunah ambunah jayate iti ambujah so that is a type of samasa called tatpurusha mahoday rajashri mahoday astu so you automatically without learning about it formally you did the vigraha vakya which is good भवती वदतु राजश्री महोदय कम्बुः इव ग्रीवः कम्बुः इत्युक्ते शङ्खः शङ्खः कम्बुग्रीवः मधुमती महोदय बिम्बम् इव अधरः यस्य सः Adharaha is lips. Lips. But
Bimbam iva, bimbam is reflection. बिम्बम् इत्यस्य अन्यर्थः अपि अस्ति. What is that called, that vegetable? I think it's called tindora in Hindi. I don't know in other languages. Oh, Dondakai, we say dondakai in Telugu. Small green vegetable. If you cut that it, is it's green on the Kovakai. outside, red on the inside. Kovakai in Tamil. Kovakai, Right, yeah. So that's actually a very common comparison in Sanskritam. Whenever they want to talk about the lips of a beautiful woman, they compare it to Dondaka. Bimba, Dondakai. You'll see it many places. महोदय बालमुकुन्दाष्टके अपि आगच्छति किम् अस्ति स्मरति वा? बालमुकुन्दाष्टके अपि अस्ति वाक्यं वा श्लोकं वा स्मरति वा? अस्तु, अनन्तरं पश्यामः. न परन्तु प्रायः तत्र अस्ति इति अस्तु, अनन्तरं पश्यामः. वदतु महोदय. मधुमती महोदय. Sorry. Bimbadaraha. बिम्बाधरः. सवर्णदीर्घसन्धि. Bimbadaraha. अत्रापि विष्णोः नाम एव और विवरणम्. अत्र what type? First type or second type? First. रामनारायण महोदय, भवतः प्रश्नः अत्र प्रायः तस्य समाधानम् अद्य दृश्यते. बिम्बम् अधरः. नपुंसकलिङ्गं पुल्लिङ्गम्. विशेषणविशेषभावः अस्ति वा अत्र? नास्ति. रोहिणी महोदय. चन्द्रबिम्बम् इव आननं यस्य सः बिम्बाननः. उत्तमं. चन्द्रबिम्बाननः. फर्स्ट टाइप और सेकंड टाइप? दिस इज फर्स्ट टाइप. फर्स्ट टाइप. उत्तमम्. अस्तु, एकः अन्यः अभ्यासः अस्ति, अग्रे करिष्यामः. क्षम्यतां, किञ्चित् विलम्बः जातः. मङ्गलश्लोकं करोमि, अनन्तरं प्रश्नाः सन्ति चेत् पृच्छन्तु. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शांति शांति शांति. हरिः ओम. श्री गुरुभ्यो नमः. हरिः ओम.